इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। मुख्याः वार्ताः। अद्य नवदिल्ल्यां प्रधानमन्त्री नरेन्द्रमोदी तथा पराग्वे देशस्य राष्ट्रपतिः सैंटियागो पेन्ना प्लासिओस् इत्येतयोः मध्ये प्रतिनिधिमण्डलस्तरीय वार्ता सञ्जाता। भारतस्य ऋतुविज्ञान विभागेन आगामिषु 5 दिनेषु पूर्वोत्तरभारते अतिवृष्टेः पूर्वानुमानं प्रकटितम्। रूस यूक्रेन प्रतिनिधिमण्डलयोः मध्ये शान्तिवार्तायाः द्वितीय सत्रम् अद्य इस्तान्बुल नगरे भविष्यति। ऑस्ट्रेलियादेशस्य शीर्ष क्रीडकः ग्लेन मैक्सवेल 13 वर्षाणां सुदीर्घक्रीडायाः अनन्तरम् अद्य एकदिवसीय अन्ताराष्ट्रिय एकदिवसीय प्रकारात् निवृत्तेः घोषणां कृतवान्। अपि च थाईलैंड ओपन अन्ताराष्ट्रिय मुष्टामुष्टि प्रतियोगितायाः चतुर्थे संस्करणे भारतेन 8 पदकैः सह स्वस्य अभियानं समाप्तम्। वार्ताः विस्तरेण। अद्य नवदिल्ल्यां प्रधानमन्त्री नरेन्द्रमोदी तथा पराग्वे देशस्य राष्ट्रपति सैंटियागो पेन्ना प्लासिओस् इत्येतयोः मध्ये प्रतिनिधिमण्डलस्तरीय वार्ता सञ्जाता। अस्मिन् अवसरे उभौ नेतारौ द्विपक्षीय सम्बन्धानां सर्वेषां पक्षाणां समीक्षां कृतवन्तौ। प्रधानमन्त्रिणा नरेन्द्रमोदिना अस्मिन् अवसरे उक्तं यत् द्वयोः देशयोः अंकीय प्रौद्योगिकी, कृषि, रक्षा, रेलमार्गादि क्षेत्रेषु महत् सम्भावनाः विद्यन्ते। भारत पराग्वे देशयोः मध्ये स्वच्छ ऊर्जा, हरित ईंधन तथा जैव ईंधन चेत्येषु क्षेत्रेषु निजसम्बन्धान् सुदृढीकर्तुं निर्णयो विहितः। सममे उभौ देशौ अन्तर्जालीय अपराधः, मादक पदार्थानाम् अवैध आदानं प्रदानं च दूरीकर्तुं निजप्रतिबद्धतां प्रकटितवन्तौ। स अवदत् यत् भारतं पराग्वे च एकीभूय आतंकवाद विरुद्धम् अस्ति। मेरा विश्वास है कि आपसी सहयोग से हम साझी समृद्धि का मार्ग प्रशस्त करेंगे। एक्सेलेंसी, हमारे पास आर्थिक सहयोग सहित डिजिटल टेक्नोलॉजी, क्रिटिकल मिनरल्स, ऊर्जा, कृषि, स्वास्थ्य, डिफेंस, रेलवे तथा स्पेस जैसे क्षेत्रों में सहयोग के नए अवसर हैं। एक्सेलेंसी, आतंकवाद के खिलाफ लड़ाई में भारत और पैराग्वे कंधे से कंधा मिलाकर खड़े हैं। राष्ट्रपतिः सैंटियागो भारतस्य त्रिदिवसीय यात्रायाम् अद्य प्रातः नवदिल्ल्यां समागतः। विदेशमन्त्री एस जयशंकरः पराग्वे देशस्य राष्ट्रपतिना सह मिलितवान्। सममे उभयोः देशयोः मध्ये अनेकेषु क्षेत्रेषु सहयोगं कर्तुं श्री प्लासिओस् वर्यस्य सकारात्मिकायाः भावनायाः मार्गदर्शनस्य च प्रशंसां विहितवान्। डॉ जयशंकरः विश्वासं प्रकटयन् अवदत् यत् उभयोः देशयोः परिचर्चायाः माध्यमेन पराग्वे दक्षिण अमेरिकादेशाभ्यां सह भारतस्य नूतनानि मार्गाणि प्रशस्तानि भविष्यन्ति। उपवेशनानन्तरं वार्ताहरैः सह परिचर्चां कुर्वन् विदेशमन्त्रालयस्य सचिवेन प्रोक्तं यत् उभौ देशौ प्रौद्योगिकीय क्षेत्रेषु सहयोगं संवर्धयितुं कार्यं कुर्वन्ति। पराग्वे लैटिन अमेरिकादेशे भारतस्य महत्वपूर्णः व्यापारिकः सहयोगी वर्तते। राष्ट्रपतिः सैंटियागो पेन्ना बुधवासरे स्वदेशं प्रत्यागमनात् पूर्वं मुम्बईनगरं गमिष्यति तथा च तत्र राजनेतारः, व्यापारिक उद्योगप्रतिनिधिभिः, तकनीकी कर्मचारिभिः सह मेलनं करिष्यति। भारतस्य ऋतुविज्ञान विभागेन आगामिषु 5 दिनेषु पूर्वोत्तरभारते अतिवृष्टेः पूर्वानुमानं प्रकटितम्। ऋतुविज्ञान विभागेन उक्तं यत् अद्य उपहिमालयीय पश्चिमबंगे, सिक्किमे, पूर्वमध्यभारतयोः अत्यधिकवृष्टिः भविष्यति। आगामिषु 7 दिनेषु एतेषु क्षेत्रेषु मध्यमवृष्टेः पूर्वानुमानं कृतम्। सिक्किमनगरे गतसायं चट्टनक्षेत्रे भूस्खलनेन 3 जनाः मृत्युमुपगताः। भूस्खलनेन समीपस्थनिवासस्थानानां क्षतिः अभवत्। भूस्खलनेन अन्येऽपि अधिकाः जनाः लुप्ताः सन्ति। उद्धारकार्यं च प्रचलति। इदानीं लाचुंगतः 16 पर्यटकाः सुरक्षितरूपेण निष्कासिताः सन्ति। 18 पर्यटनवाहनानां प्रथमः समूहः अद्य लोअर दजोंगु नगरस्य फिदांग नगरं सफलतया प्राप्तवान्। वार्ताहरैः सह चर्चायां लाचुंग नगरस्य मण्डलाधिकारी अनंत जैनः लाचुंग नगरे समागताः पर्यटकाः उद्धारिताः इति पुष्टिं कृतवान्। The tourists who were stranded in Lachung, they have been rescued, and we started in the morning around 8 o'clock from Lachung, and approximately the tourist count is 1600, including 750 male and 560 approx female, and children are 380. There are around 285 vehicles and 16 bikes, and they were stranded since 30 because due to everybody knows that in 29th evening there was a very huge flow of water was due to flash flood or maybe the cloud burst.
so there were multiple landslides across Lachung to Fidang. उत्तर-पश्चिम भारते गुरुवासरपर्यन्तं जम्मूकश्मीरे लद्दाखे गिलगिटे बाल्टिस्ताने मुज़फ्फराबादे हिमाचलप्रदेशे उत्तराखण्डे पञ्जाबे हरियाणायां चण्डीगढे दिल्ल्यां च वज्रपातेन सह वर्षा भविष्यति। केरलमाहे तटीय कर्नाटक दक्षिणद्वीपीय भारतेषु च बुधवासरपर्यन्तम् एतादृशी एव स्थितिः अपेक्षा अस्ति। रूस यूक्रेन प्रतिनिधिमण्डलयोः मध्ये शान्तिवार्तायाः द्वितीयसत्रम् अद्य इस्तान्बुल नगरे भविष्यति। रूसी प्रतिनिधिमण्डलस्य नेतृत्वं राष्ट्रपतेः सहायकः व्लादिमिर मेडेन्स्की करोति। तत्र उपविदेशमन्त्री मिखाइल गैलुजिन, यूक्रेनदेशस्य रक्षामन्त्री रुस्तम उमरोवः स्वदेशस्य प्रतिनिधिमण्डलस्य नेतृत्वं करोति। तुर्कीये देशस्य विदेशमन्त्री हकन फिदान इत्यनेन सञ्चालितेऽस्मिन् उपवेशने तुर्कीये देशस्य राष्ट्रिय गुप्तचर संघटनस्य निदेशकः इब्राहिम कालिन इत्यस्य उपस्थितिः अपेक्षा अस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय प्रौद्योगिकी संस्थान कानपुर इत्यनेन अद्य 25,20सहस्रतमवर्षस्य जेईई एडवांस्ड परीक्षायाः परिणामोद्घोषितः। छात्राः रिजल्ट 25.jeeadv.ac.in इत्यत्र स्वस्य परिणामाः द्रष्टुं शक्नुवन्ति। भारतीय प्रौद्योगिकी संस्थासु स्नातक पाठ्यक्रमेषु तथा च तकनीकी शिक्षायाः अन्येषु सहभागी संस्थासु प्रवेशार्थम् एषा परीक्षा आयोज्यते। अस्यां परीक्षायां शीर्षस्थानं रजितगुप्ता इत्यनेन द्वितीयस्थानं च सक्षम जिन्दलेन प्राप्तम्। तेलंगानाप्रदेशः अद्य स्वस्य स्थापना दिवसोत्सवम् आमानयति। अस्मिन् अवसरे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च राज्यस्य जनेभ्यः शुभकामनां प्रदत्तवन्तः। राष्ट्रपतिः द्रौपदी मुर्मुः सामाजिकपटलीय सन्देशमाध्यमेन प्रोक्तवती यत् तेलंगानाप्रदेशस्य सांस्कृतिक रिक्थः समृद्धः अस्ति तथा च राज्यस्य आर्थिक प्रौद्योगिकी विकासः सजीवाधुनिकः च वर्तते। उपराष्ट्रपतिः जगदीप धनखड़ उक्तवान् यत् राज्यं विशिष्ट सांस्कृतिक परिचयेन प्रसिद्धम् अस्ति। ऑस्ट्रेलिया देशस्य शीर्ष क्रिकेट क्रीडकः ग्लेन मैक्सवेल 13 वर्षाणां सुदीर्घ क्रीडायाः अनन्तरम् अद्य एकदिवसीय अन्ताराष्ट्रिय एकदिवसीय प्रकारात् निवृत्तेः घोषणां कृतवान्। सः 15,2000तमे वर्षे 23,2000तमे वर्षे च आईसीसी विश्वचषक विजेत्री ऑस्ट्रेलिया दलस्य क्रीडकः आसीत्। थाईलैंड ओपन अन्ताराष्ट्रिय मुष्टामुष्टि प्रतियोगितायाः चतुर्थे संस्करणे भारतेन 8 पदकैः सह स्वस्य अभियानं समाप्तम्। दीपक नवतमरः च ह्यः 2 स्वर्णपदकौ विजितवन्तौ। मुख्यवार्ताः पुनरेकवारम्। अद्य नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी तथा पराग्वे देशस्य राष्ट्रपतिः सैंटियागो पेन्ना प्लासियोस इत्येतयोः मध्ये प्रतिनिधिमण्डलस्तरीय वार्ता सञ्जाता। भारतस्य ऋतुविज्ञान विभागेन आगामिषु 5 दिनेषु पूर्वोत्तरभारते अतिवृष्टेः पूर्वानुमानं प्रकटितम्। रूस यूक्रेन प्रतिनिधिमण्डलयोः मध्ये शान्तिवार्तायाः द्वितीयसत्रम् अद्य इस्तान्बुल नगरे भविष्यति। ऑस्ट्रेलिया देशस्य शीर्ष क्रिकेट क्रीडकः ग्लेन मैक्सवेल 13 वर्षाणां सुदीर्घ क्रीडायाः अनन्तरम् अद्य एकदिवसीय अन्ताराष्ट्रिय एकदिवसीय प्रकारात् निवृत्तेः घोषणां कृतवान्। अपि च थाईलैंड ओपन अन्ताराष्ट्रिय मुष्टामुष्टि प्रतियोगितायाः चतुर्थे संस्करणे भारतेन 8 पदकैः सह स्वस्य अभियानं समाप्तम्। इति वार्ताः।